हरि ओं नमस्कारः। एतत् भाषाकौशलस्य 21तमं दृश्यम्। अत्र सर्वः जनाः अस्मिन् विषये किञ्चित् ज्ञास्यामः। So welcome to this 21st episode of this भाषाकौशलम्. We will learn something about सर्वः जनाः. इदानीं कानिचन वाक्यानि वयं पश्यामः यत्र सर्वशब्दः प्रयुक्तः वर्तते। उदाहरणं सर्वे जनाः आगच्छन्ति, सर्वे उपविशन्तु, अनन्तरं सर्वे भवन्तु सुखिनः। अत्र एतेषु वाक्येषु सर्वशब्दः प्रयुक्तः वर्तते, परन्तु अत्र एतेषु वाक्येषु दोषः नास्ति। अतः दोषः अस्ति वा इति न चिन्तनीयम्, अत्र दोषः नास्ति। परन्तु इदानीम् अस्मिन् दृश्ये सर्वशब्दं प्रति इतोपि अधिकं किञ्चित् ज्ञास्यामः। अत्र सर्वशब्दः सर्वनामशब्दः वर्तते। यथा एतत् तत् युष्मद् अस्मत् एते शब्दाः सन्ति, तद्वत् सर्वशब्दः अपि सर्वनामशब्दः वर्तते। तद्वत् एव सर्वशब्दः त्रिषु लिङ्गेषु त्रिषु वचनेषु तद्वत् एव सर्वासु विभक्तिषु च सर्वशब्दः वर्तते। यथा अत्र पुंलिङ्गं सर्वशब्दं स्वीकुर्मः चेत् एतादृशानि रूपाणि भवन्ति। सर्वः सर्वो सर्वे एवम् 21 रूपाणि तत्र भवन्ति। तत्र त्रिषु वचनेषु तथा सप्तसु विभक्तिषु अपि रूपाणि भवन्ति। इदानीं सर्वशब्दस्य कः अर्थः इति चेत् यथा अनेकत्वं तथा बहुत्वं यत्र यत्र वयं वक्तुम् इच्छामः तत्र सर्वशब्दप्रयोगः भवति। बहुत्वम् इति वदामः, परन्तु तत्र शब्दपाठं पश्यामः चेत् तत्र एकवचनान्तानि रूपाणि अपि दृश्यन्ते, तथा द्विवचनान्तानि रूपाणि अपि दृश्यन्ते। बहुवर्ते एव सर्वशब्दः प्रयुज्यते इति चेत् तर्हि किमर्थं तत्र एकवचनं द्विवचनं दृश्यते, अथवा कुत्र एकवचनप्रयोगः कुत्र द्विवचनप्रयोगः करणीयः इति प्रश्नः आयाति। तस्मिन् विषये इदानीं वयं ज्ञास्यामः। अत्र सर्वशब्दस्य प्रयोगः द्विधा भवति। कथमिति पश्यामः। तत्र सर्वे जनाः आगच्छन्ति इत्यत्र जनाः इति एकः समुदायः वर्तते। तस्मिन् समुदाये अवयवाः बहवः सन्ति। के ते अवयवाः? जनाः एव तस्मिन् समुदाये अवयवाः। अतः जनाः तस्मिन् समुदाये सन्ति, जनाः तस्य समुदायस्य अवयवाः भवन्ति। इदानीं यत्र यत्र अवयवानां संख्यायाः विवक्षा भवति तत्र तत्संख्यानुगुणं सर्वशब्दस्य वचनं भवति। परन्तु यत्र अवयवगतसंख्यायाः विवक्षा न भवति तत्र सर्वशब्दस्य एकवचनप्रयोगः एव क्रियते। अतः सर्वशब्दस्य प्रयोगः द्विधा क्रियते। एकत्र अवयवगतसंख्यायाः विवक्षया तथा अवयवगतसंख्यायाः अविवक्षया। अतः यत्र संख्यायाः अविवक्षया प्रयोगः क्रियते तादृशः शब्दः अनुद्भूतावयवः सर्वशब्दः। तद्वदेव यत्र संख्यायाः विवक्षा भवति सः सर्वशब्दः उद्भूतावयवः सर्वशब्दः इति ज्ञायते। इदानीम् अनुद्भूतावयवः सर्वशब्दः इति चेत् समुदायं स्वीकुर्मः। समुदाये कति अवयवाः सन्ति इति अस्माभिः न चिन्त्यते। अत्र समुदायस्य एकत्वं स्वीकृत्य सर्वशब्दस्य एकवचनप्रयोगः भवति। अत्र उदाहरणं पश्यामः। सर्वः जनः आगच्छति इत्यत्र सर्वे जनाः आगच्छन्ति इत्येव तत्र अर्थः गम्यते। परन्तु जन इति कश्चन समुदायः वर्तते। तस्मिन् समुदाये कति अवयवाः सन्ति, अत्र एकः अवयवः वा द्वौ अवयवौ वा अथवा बहवः अवयवाः सन्ति वा
इति अत्र यदि वक्तुं न इच्छामः तदानीम् एकवचनप्रयोगः सर्वः जनः आगच्छति तत्र एकः जनः भवेत् द्वौ जनौ भवेताम् तद्वदेव द्व्यधिकजनाः अपि भवेयुः तद्वदेव अग्रे सर्वः उपविशतु अत्रापि जनसमुदायः वर्तते सर्वः अपि समुदायः उपविशतु इति तत्र अर्थः तत्र समुदाये कति अवयवाः सन्ति इति अस्माभिः न मन्यते अतः अत्र एकवचनप्रयोगः एतादृशः सर्वशब्दः अनुद्भूतावयवः सर्वशब्दः इति तद्वदेव उद्भूतावयवः सर्वशब्दः इति चेत् अयं शब्दः एव अस्माभिः सर्वत्र प्रयुज्यते एतानि उदाहरणानि वयं पूर्वं दृष्टवन्तः यथा तत्र सर्वे जनाः आगच्छन्ति अत्र जनसमुदायः वर्तते जनसमुदाये जनानां संख्या द्वयाधिका अस्ति इति वयं जानीमः अतः तत्र बहुवचनप्रयोगः तत्र क्रियते सर्वे जनाः आगच्छन्ति इत्येव तद्वदेव यत्र वयं समुदाये द्वौ एव अवयवौ भवतः इति सम्यक् वयं जानीमः तदानीं सर्वशब्दस्य द्विवचनप्रयोगः शक्यते उदाहरणं पुत्रौ द्वौ एव स्तः इति चिन्तयन्तु अत्र पुत्रसमुदायम् उद्दिश्य यत्किमपि वक्तुं वयम् इच्छामः तदानीं सर्वशब्दं प्रयोक्तुं शक्नुमः तदानीं द्विवचनप्रयोगः भवति यथा सर्वौ पुत्रौ आगच्छतः इति चेत् अत्र पुत्रसमुदायः वर्तते पुत्रसमुदाये द्वौ एव अवयवौ भवतः द्वौ अवयवौ इत्युक्ते तत्र द्वौ पुत्रौ एव तत्र स्तः इति अर्थः अतः इदानीं द्वौ अपि पुत्रौ आगच्छतः इति चेत् सर्वौ पुत्रौ आगच्छतः इति प्रयोगः तदानीं तत्र सर्वे पुत्राः आगच्छन्ति इति असाधु प्रयोगः इदानीं यदि चत्वारः पुत्राः भवन्ति तदानीं सर्वे पुत्राः आगच्छन्ति अथवा त्रयः पुत्राः भवन्ति चेत् सर्वे पुत्राः आगच्छन्ति इति साधु प्रयोगः परन्तु यत्र द्वौ एव पुत्रौ स्तः द्वौ अपि आगच्छतः तदानीं सर्वौ पुत्रौ आगच्छतः यतः पुत्रसमुदाये द्वौ एव अवयवौ स्तः एतादृशः सर्वशब्दः उद्भूतावयवः सर्वशब्दः इति उच्यते अतः अनुद्भूतावयवसर्वशब्दे समुदायस्य एकत्वं स्वीकृत्य एकवचनप्रयोगः क्रियते उद्भूतावयवः इत्यत्र समुदायस्य अवयवगतसंख्यां मनसि निधाय तदनुगुणं तत्र सर्वशब्दस्य वचनप्रयोगः क्रियते एतद् वयं सम्यक् ज्ञास्यामः अतः सर्वः जनः आगच्छति अथवा सर्वे जनाः आगच्छन्ति तत् उभयत्रापि समानः एव अर्थः इदानीं यदि सर्वः जनः आगच्छति वदामः चेत् तत्र सर्वे जनाः आगच्छन्ति इत्येव तत्र अर्थः गम्यते परन्तु सूक्ष्मः भेदः अयमेव तत्र अवयवगतसंख्यायाः अविवक्षात्वम् अस्ति यत्र एकवचनप्रयोगः भवति अस्तु इदानीं तद्वदेव सर्वशब्दस्य अन्यः अपि अर्थः अथवा अन्यस्मिन् अपि अर्थे सर्वशब्दः प्रयुज्यते परिमाणार्थे इति इन् द मीनिङ्ग् आफ् मेशर् वि यूस् सर्वशब्द अत्र परिमाणवाचकः सर्वशब्दः कथं प्रयुज्यते इति चेत् उदाहरणं बालकः सर्वं जलं पिबति अत्र जलम् अस्ति परन्तु अत्र जलस्य एकत्वं बहुत्वम् इत्येवं न स्वीक्रियते अत्र परन्तु जलस्य सम्पूर्णं जलम् इत्येवं अत्र अर्धं जलं वा पूर्णं जलं वा एवं तत्र यत्र परिमाणम् इष्यते तत्र सम्पूर्णं जलं सः बालकः पिबति इत्यस्मिन् अर्थे तत्र सर्वशब्दः अतः बालकः सर्वं जलं पिबति एवं प्रयोगः भवति तद्वत् एव अन्यत्र अपि यत्र यत्र परिमाणार्थे सर्वशब्दः इष्यते एतादृशमेव तत्र एकवचनप्रयोगः तत्र कर्तुं शक्यते इति ज्ञातव्यम् इदानीम् अयं विषयः शास्त्रे कुत्र अस्ति इति जिज्ञासा भवति चेत् तेषां कृते इदम् अत्र आमि सर्वनामनः सुट् इति अष्टाध्याय्याः सूत्रं वर्तते
अत्र बालमनोरमा टीकायाम् इमानि वाक्यानि दृश्यन्ते। न च सर्वशब्दस्य बहुत्वव्यापक सर्वत्वात्मक धर्मविशेष प्रवृत्तिनिमित्तकत्वात् बहुवचनमेव न्याय्यम् इति वाच्यम्। सर्वशब्दो हि बहुअवयवारब्ध समुदाये वर्तते। तत्र यदा अनुद्भूतावयवः समुदायः विवक्षितस्तदा भवत्येकवचनं यथा सर्वो लोक इति। अत्र स्पष्टतया उक्तं यत्र अनुद्भूतावयवः समुदायः विवक्षितः भवति इत्युक्ते संख्यायाः विवक्षा न भवति, तत्र एकवचनमेव भवति। यथा सर्वः लोकः इत्युक्ते सर्वे लोकाः इत्यस्मिन् अर्थे लोकानां संख्यायाः अविवक्षायां सर्वः लोकः इति प्रयोगः। यदि तत्र सर्वशब्दः बहुअवयवारब्धसमुदाये वर्तते तत्र बहुवचनमेव न्याय्यम्। यत्र संख्यायाः विवक्षा भवति तत्र बहुवचनमेव प्रयोक्तव्यम् इत्येतद् अस्याः व्याख्यायाः अर्थः। Yeah, that is all I wanted to share as part of this short video. And if you have any questions or if you have any other things to share, please post them on the comment section below in the video. And hope this video is useful. Please subscribe to this channel and share this with your friends and interested groups. And धन्यवादः। वयम् अग्रिम दृश्ये वयं मिलिष्यामः।